श्रीसूक्त हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनात् प्रबोधिनीं श्रियं देवीमुपहुवे श्रीर्मार्देवी जुष्टां कां सोस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णा त्वामिहोपवहे श्रियं चन्द्राप्रभासां यस्यां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्मे लक्ष्मी मे नश्यतां वृणे आदित्यवर्णे तप्सोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्व यस्य फलानि तपसा नुदन्तु यान्तरायाश्च बाह्या अलक्ष्मी उपैतु मां देवसख कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धि ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्नुद मे गृहात् गन्धं द्वारां दुरादर्शां नित्यपुष्टां करिष्णीम् ईश्वरीं सर्वभूतानां त्वामिहोपवहे श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीशैतामशः कर्दमेन प्रजाभूता मयि संभव कर्दम श्रियं वायस्मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लीतवस्मे गृहे निचदेवीं मातरं श्रियं वायस्मे कुले आर्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह आर्द्रां यक्कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्युषन्विन्देयं पुरुषानहम् यशुचि प्रहतो भूत्वा जुह्यादाज्यमन्वहम् सूक्तं पञ्चदशर्चं च श्रीकामः सततै जपेत् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्।